दीपलक्ष्मी नमस्तुभ्यं सर्वमङ्गलरूपिणी आयुरारोग्यैश्वर्यं याजीवमरोगतम्। ॐ ह्रीं श्रीं ह्रीं दीपलक्ष्मी देव्यै नमः। दीपदेवी महादेवी सर्वविद्याप्रकाशिनी विद्यां देहि श्रियं देहि सर्वकाम्यश्च देहि मे। ॐ ह्रीं श्रीं ह्रीं दीपलक्ष्मी देव्यै नमः। दीपज्योति नमस्तुभ्यं सर्वदेवस्वरूपिणी सौख्यं देहि बलं देहि साम्राज्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं दीपज्योतिषे नमः। ज्योतिलक्ष्मी नमस्तुभ्यं सर्वशक्तिविलासिनी गृहं देहि धनं देहि विद्यां देहि महेश्वरी। ॐ ह्रीं श्रीं ह्रीं ज्योतिलक्ष्म्यै नमः। आदिलक्ष्मी नमस्तुभ्यं सर्वशक्तिस्वरूपिणी गृहं देहि फलं देहि धान्यं देहि सुरेश्वरी। ॐ ह्रीं श्रीं ह्रीं आदिलक्ष्म्यै नमः। धनलक्ष्मी नमस्तुभ्यं धनधान्यविवर्धिनी धान्यं देहि धनं देहि राज्यं देहि रमेश्वरी। ॐ ह्रीं श्रीं ह्रीं धनलक्ष्म्यै नमः। धान्यलक्ष्मी नमस्तेस्तु दानशीलस्वरूपिणी श्रियं देहि गृहं देहि व्रीहि देहि धनेश्वरी। ॐ ह्रीं श्रीं ह्रीं धान्यलक्ष्म्यै नमः। विद्यालक्ष्मी नमस्तेस्तु सर्वविद्याप्रदायिनी विद्यां देहि जयं देहि सर्वत्र विजयं सदा। ॐ ह्रीं श्रीं ह्रीं विद्यालक्ष्म्यै नमः। धैर्यलक्ष्मी नमस्तुभ्यं सर्वशौर्यप्रदायिनी वीर्यं देहि जयं देहि धैर्यं देहि श्रियेश्वरी। ॐ ह्रीं श्रीं ह्रीं धैर्यलक्ष्म्यै नमः। जयलक्ष्मी नमस्तुभ्यं सर्वत्र जयदायिनी जयं देहि श्रियं देहि विजयं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं जयलक्ष्म्यै नमः। विजयलक्ष्मी नमस्तेस्तु सर्वत्र विजयं वहे वीर्यं देहि वरं देहि शौर्यं देहि जनेश्वरी। ॐ ह्रीं श्रीं ह्रीं विजयलक्ष्म्यै नमः। वीरलक्ष्मी नमस्तुभ्यं वीरधीराविदायिनी धैर्यं देहि जयं देहि वीर्यं देहि जयेश्वरी। ॐ ह्रीं श्रीं ह्रीं वीरलक्ष्म्यै नमः। राज्यलक्ष्मी नमस्तुभ्यं सर्वसाम्राज्यदायिनी राज्यं देहि श्रियं देहि राजेश्वरी नमोऽस्तुते। ॐ ह्रीं श्रीं ह्रीं राज्यलक्ष्म्यै नमः। वरलक्ष्मी नमस्तेस्तु सौमाङ्गल्यविवर्धिनी मेधां देहि प्रियं देहि माङ्गल्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं वरलक्ष्म्यै नमः। हेमलक्ष्मी नमस्तुभ्यं कनकवर्णस्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्म्यै नमः। गृहलक्ष्मी नमस्तुभ्यं शङ्खपद्मनिधीश्वरी शान्तिं देहि श्रियं देहि यशो देहि द्विषो जहि। ॐ ह्रीं श्रीं ह्रीं गृहलक्ष्म्यै नमः।
अन्नलक्ष्मी नमस्तुभ्यं अन्नपूर्णस्वरूपिणी अन्नं देहि घृतं देहि इष्टान्नं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं अन्नलक्ष्म्यै नमः। गोलक्ष्मी नमस्तेस्तु गोवर्धनधनप्रिये गवां देहि प्रियां देहि सर्वं देहि शिवेश्वरी। ॐ ह्रीं श्रीं ह्रीं गोलक्ष्म्यै नमः। कीर्तिलक्ष्मी नमस्तुभ्यं आदिमूलप्रियेश्वरी कीर्तिं देहि शुभं देहि शोभनं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं कीर्तिलक्ष्म्यै नमः। सन्तानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं सन्तानलक्ष्म्यै नमः। रूपलक्ष्मी नमस्तुभ्यं सौन्दर्यलहरीश्वरी रूपं देहि प्रियं देहि लावण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं सौन्दर्यलक्ष्म्यै नमः। भोगलक्ष्मी नमस्तुभ्यं सर्वसन्तोषदायिनी भोगं देहि श्रियं देहि सौभाग्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं भोगलक्ष्म्यै नमः। भाग्यलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यशालिनी मतिं देहि गतिं देहि मङ्गलं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं भाग्यलक्ष्म्यै नमः। सीतालक्ष्मी नमस्तुभ्यं रामानन्दप्रदायिनी पतिं देहि प्रियं देहि भर्तारं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं सीतालक्ष्म्यै नमः। पुष्टिलक्ष्मी नमस्तेस्तु सर्वसन्तुष्टिकारिणी पुष्टिं देहि दृढं देहि पुत्रवृद्धिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं पुष्टिलक्ष्म्यै नमः। तुष्टिलक्ष्मी नमस्तुभ्यं नारायणसमाश्रिते तुष्टिं देहि मतिं देहि दुष्टारिष्टनिवारिणी। ॐ ह्रीं श्रीं ह्रीं तुष्टिलक्ष्म्यै नमः। कान्तिलक्ष्मी नमस्तुभ्यं सर्वशोभनकारिणी कान्तिं देहि प्रियं देहि सर्वकामार्थसाधके। ॐ ह्रीं श्रीं ह्रीं कान्तिलक्ष्म्यै नमः। राधालक्ष्मी नमस्तुभ्यं वेणुगानविनोदिनी मेधां देहि प्रियं देहि महामङ्गलरूपिणी। ॐ ह्रीं श्रीं ह्रीं राधालक्ष्म्यै नमः। शान्तिलक्ष्मी नमस्तेस्तु परब्रह्मस्वरूपिणी शान्तं देहि यशो देहि देहि मे रमाश्रियम्। ॐ ह्रीं श्रीं ह्रीं शान्तिलक्ष्म्यै नमः। मेधालक्ष्मी नमस्तुभ्यं मधुसूदनकामिनी बुद्धि देहि श्रियं देहि महामेधाराव देहि मे। ॐ ह्रीं श्रीं ह्रीं मेधालक्ष्म्यै नमः। प्रज्ञालक्ष्मी नमस्तेस्तु प्रधानपुरुषेश्वरी मेधां देहि कृपां देहि महीं देहि जनेश्वरी। ॐ ह्रीं श्रीं ह्रीं प्रज्ञालक्ष्म्यै नमः। भूमिलक्ष्मी नमस्तेस्तु सर्वसस्यप्रदायिनी महीं देहि श्रियं देहि महामहिमशालिनी। ॐ ह्रीं श्रीं ह्रीं भूलक्ष्म्यै नमः। भुवनलक्ष्मी नमस्तेस्तु भुवनेश्वरी नमोऽस्तुते सस्यं देहि धनं देहि भवनं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं
भुवनलक्ष्म्यै नमः। दयालक्ष्मी नमस्तेस्तु दामोदरप्रियङ्करी। दयां देहि कृपां देहि धरणीधरवल्लभे। ॐ ह्रीं श्रीं ह्रीं दयालक्ष्म्यै नमः। शुभलक्ष्मी नमस्तुभ्यं शुभप्रदगृहेश्वरी। शुभं देहि धनं देहि शोभनं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं शुभलक्ष्म्यै नमः। क्षेमलक्ष्मी नमस्तुभ्यं सर्वक्षेत्रनिवासिनी। क्षेमं देहि श्रियं देहि योगक्षेमं महेश्वरी। ॐ ह्रीं श्रीं ह्रीं क्षेमलक्ष्म्यै नमः। लाभलक्ष्मी नमस्तुभ्यं ललिते परमेश्वरी। लाभं देहि धनं देहि कारुण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं लाभलक्ष्म्यै नमः। गजलक्ष्मी नमस्तुभ्यं गृहलक्ष्मी नमोऽस्तुते। गृहं देहि श्रियं देहि गजेन्द्रवरदाश्रिते। ॐ ह्रीं श्रीं ह्रीं गजलक्ष्म्यै नमः। कृपालक्ष्मी नमस्तुभ्यं कृष्णपत्नी नमोऽस्तुते। कृपां देहि दयां देहि गरुडध्वजवल्लभे। ॐ ह्रीं श्रीं ह्रीं कृपालक्ष्म्यै नमः। बिल्वलक्ष्मी नमस्तुभ्यं अच्युतप्राणनायके। सौख्यं देहि ध्रुवं देहि आरोग्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं आरोग्यलक्ष्म्यै नमः। दुर्गालक्ष्मी नमस्तेस्तु चण्डमुण्डविनाशिनी। सुखं देहि दयां देहि विजयं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं दुर्गालक्ष्म्यै नमः। रसलक्ष्मी नमस्तुभ्यं मधुरापुरवासिनी। दिने मयि कृपां कृत्वा मधुरं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं रसलक्ष्म्यै नमः। स्थिरलक्ष्मी नमस्तुभ्यं श्रीधरप्रियभामिनी। भक्तिं देहि प्रियं देहि मुक्तिमार्गप्रदर्शिनी। ॐ ह्रीं श्रीं ह्रीं स्थिरलक्ष्म्यै नमः। द्वारलक्ष्मी नमस्तुभ्यं द्वारकानायकप्रिये। श्रियं देहि गृहं देहि देहि मे भवनं सदा। ॐ ह्रीं श्रीं ह्रीं द्वारलक्ष्म्यै नमः। सत्यलक्ष्मी नमस्तुभ्यं नित्यकल्याणदायिनी। क्षेमं देहि वरं देहि साम्राज्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं सत्यलक्ष्म्यै नमः। योगालक्ष्मी नमस्तुभ्यं सिद्धिबुद्धिप्रदायिनी। भोगं देहि सुखं देहि योगसिद्धिं च देहि मे। ॐ ह्रीं श्रीं ह्रीं योगलक्ष्म्यै नमः। बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी। बुद्धिसिद्धिप्रदं देहि भुक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्म्यै नमः। भुवनलक्ष्मी नमस्तुभ्यं भुवनाधारवाहिनी। गृहं देहि श्रियं देहि भवनं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं भुवनलक्ष्म्यै नमः। वीणालक्ष्मी नमस्तुभ्यं सदा मधुरभाषिणी। गीतां देहि स्वरं देहि गानं देहि सरस्वती। ॐ ह्रीं श्रीं ह्रीं वीणालक्ष्म्यै नमः। वर्णलक्ष्मी नमस्तुभ्यं स्वर्णाकर्षणभैरवी। वर्णं देहि वरं देहि सुवर्णं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं वर्णलक्ष्म्यै नमः। कमललक्ष्मी नमस्तेस्तु
कमलेश्वरि नमोऽस्तु ते। कीर्तिं देहि शान्तिं देहि फलं देहि मे सौगन्धि। ॐ ह्रीं श्रीं ह्रीं कमलक्ष्म्यै नमः। कारुण्यलक्ष्मि नमस्तेऽस्तु कारुण्येश्वरि नमोऽस्तु ते। करुणं देहि दयां देहि कृपां देहि मे करुणेश्वरि। ॐ ह्रीं श्रीं ह्रीं कारुण्यलक्ष्म्यै नमः। श्रीलक्ष्मी नमस्तेऽस्तु श्रीमहादेवी नमोऽस्तु ते। धनं देहि जयं देहि सौख्यं देहि मे नित्यकल्याणि। ॐ ह्रीं श्रीं ह्रीं श्रीमहालक्ष्म्यै नमः। स्वर्णलक्ष्मी नमस्तेऽस्तु सुवर्णरूपे नमोऽस्तु ते। सुवर्णं देहि सुचलं देहि सुदेहं देहि मे स्वर्णधारिणि। ॐ ह्रीं श्रीं ह्रीं स्वर्णलक्ष्म्यै नमः। फलरूपलक्ष्मी नमस्तेऽस्तु सम्पूर्णरूपे नमोऽस्तु ते। फलं देहि बलं देहि धनं देहि मे फलदात्री। ॐ ह्रीं श्रीं ह्रीं फलरूपलक्ष्म्यै नमः। रत्नलक्ष्मी नमस्तेऽस्तु रत्नेश्वरि नमोऽस्तु ते। रत्नं देहि श्रियं देहि कीर्तिं देहि मे प्रकाशिनी। ॐ ह्रीं श्रीं ह्रीं रत्नलक्ष्म्यै नमः। त्रिकाललक्ष्मि नमस्तेऽस्तु त्रिकालेश्वरि नमोऽस्तु ते। जयं देहि श्रियं देहि विजयं देहि मे ज्ञानसम्पन्नायै। ॐ ह्रीं श्रीं ह्रीं त्रिकाललक्ष्म्यै नमः। ब्रह्माण्डलक्ष्मि नमस्तेऽस्तु जननी महालक्ष्मि नमोऽस्तु ते। क्षेमं देहि श्रियं देहि योगक्षेमं वसुप्रदायै। ॐ ह्रीं श्रीं ह्रीं ब्रह्माण्डलक्ष्म्यै नमः। हिमलक्ष्मी नमस्तेऽस्तु हिमेश्वरि नमोऽस्तु ते। जलं देहि प्रियं देहि योगं देहि मे कमलायै। ॐ ह्रीं श्रीं ह्रीं हिमलक्ष्म्यै नमः। पीताम्बरलक्ष्मि नमस्तेऽस्तु प्रकाशधारि नमोऽस्तु ते। शुभं देहि प्रकाशं देहि शोभनं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं पीताम्बरलक्ष्म्यै नमः। सन्तोषलक्ष्मि नमस्तेऽस्तु नित्यशोभिनि नमोऽस्तु ते। शोभं देहि सन्तोषं देहि साधनं देहि मे सर्वार्थसाधकी। ॐ ह्रीं श्रीं ह्रीं सन्तोषलक्ष्म्यै नमः। नित्यलक्ष्मी नमस्तेऽस्तु कृष्णपत्नी नमोऽस्तु ते। सत्यं देहि साधकं देहि प्रियं देहि मे सौन्दर्येश्वरी। ॐ ह्रीं श्रीं ह्रीं सत्यलक्ष्म्यै नमः। आरोग्यलक्ष्मि नमस्तेऽस्तु दारिद्र्यरहिति नमोऽस्तु ते। आरोग्यं देहि आयुः देहि सौभाग्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं आरोग्यलक्ष्म्यै नमः। चतुर्भुजलक्ष्मि नमस्तेऽस्तु महालक्ष्मी नमोऽस्तु ते। कृपां देहि मधुरं देहि भाग्यं देहि मे कोमलाङ्गी। ॐ ह्रीं श्रीं ह्रीं चतुर्भुजलक्ष्म्यै नमः। विश्वलक्ष्मी नमस्तेऽस्तु विश्वमूर्ते नमोऽस्तु ते। सुखं देहि दयां देहि विजयं देहि मे विश्वभद्री। ॐ ह्रीं श्रीं ह्रीं विश्वलक्ष्म्यै नमः। प्रियं लक्ष्मी नमस्तेऽस्तु पतिव्रते नमोऽस्तु ते। सौख्यं देहि सौभाग्यं देहि सौशील्यं देहि मे पतिप्रिये। ॐ ह्रीं श्रीं ह्रीं विष्णुप्रिये लक्ष्म्यै नमः। गीतलक्ष्मी नमस्तेऽस्तु रागमूर्ते नमोऽस्तु ते। गीतं देहि रागं देहि शान्तं देहि मे गीतरूपे।
ॐ ह्रीं श्रीं ह्रीं गीतलक्ष्म्यै नमः। स्तोत्रलक्ष्मी नमस्तेस्तु रमेश्वरी नमोऽस्तु ते। स्तोत्रं देहि मन्त्रं देहि श्लोकं देहि मे स्तोत्रप्रिये। ॐ ह्रीं श्रीं ह्रीं स्तोत्रलक्ष्म्यै नमः। भुक्तिलक्ष्मी नमस्तेस्तु भक्ष्यरूपे नमोऽस्तु ते। भुक्तं देहि अन्नं देहि सर्वं देहि मे भुक्तिदात्री। ॐ ह्रीं श्रीं ह्रीं भुक्तिलक्ष्म्यै नमः। प्राज्ञलक्ष्मी नमस्तेस्तु आज्ञाकारी नमोऽस्तु ते। प्रज्ञं देहि कीर्तिं देहि कृपां देहि मे प्राज्ञवन्द्ये। ॐ ह्रीं श्रीं ह्रीं प्राज्ञलक्ष्म्यै नमः। भक्तिलक्ष्मी नमस्तेस्तु मोक्षकारी नमोऽस्तु ते। मोक्षं देहि कृपां देहि दयां देहि मे भक्तिगम्ये। ॐ ह्रीं श्रीं ह्रीं भक्तिलक्ष्म्यै नमः। दिव्यलक्ष्मी नमस्तेस्तु महाशक्ति नमोऽस्तु ते। दीने मयि कृपां कृत्वा मधुरं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं दिव्यलक्ष्म्यै नमः। कृष्णलक्ष्मी नमस्तेस्तु मधुरापुरवासिनि नमोऽस्तु ते। क्षेमं देहि वरं देहि साम्राज्यं देहि मे कृष्णरूपे। ॐ ह्रीं श्रीं ह्रीं कृष्णलक्ष्म्यै नमः। समुद्रलक्ष्मी नमस्तेस्तु भूतनये नमोऽस्तु ते। धैर्यं देहि जयं देहि वीरं देहि मे जयेश्वरी। ॐ ह्रीं श्रीं ह्रीं समुद्रलक्ष्म्यै नमः। हृदयलक्ष्मी नमस्तेस्तु वैकुण्ठवासिनी नमोऽस्तु ते। गृहं देहि श्रियं देहि भवनं देहि मे परमात्मिकायै। ॐ ह्रीं श्रीं ह्रीं हृदयलक्ष्म्यै नमः। श्वेताम्बरलक्ष्मी नमस्तुभ्यं नानालङ्कारभूषिते। शान्तिं देहि क्रान्तिं देहि भ्रान्तारिष्टनिवारिणि। ॐ ह्रीं श्रीं ह्रीं श्वेताम्बरलक्ष्म्यै नमः। सूक्ष्मरूपलक्ष्मी नमस्तुभ्यं महाशक्ते महोदरे। शक्तिं देहि भक्तिं देहि महारौद्रे। ॐ ह्रीं श्रीं ह्रीं सूक्ष्मरूपलक्ष्म्यै नमः। महामाया लक्ष्मी नमस्तुभ्यं महापापविनाशिनी। मेधां देहि कृपां देहि महामङ्गलरूपिणी। ॐ ह्रीं श्रीं ह्रीं महामाया लक्ष्म्यै नमः। मुग्धलक्ष्मी नमस्तुभ्यं सौन्दर्यस्वरूपिणी। शोभं देहि सर्वं देहि लावण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं मुग्धलक्ष्म्यै नमः। गोपालक्ष्मी नमस्तेस्तु गोवर्धनधरप्रिये। सुमं देहि क्षीरं देहि धनं देहि गोपेश्वरी। ॐ ह्रीं श्रीं ह्रीं गोपालक्ष्म्यै नमः। धरलक्ष्मी नमस्तुभ्यं लोकशोकविनाशनकारिणी। स्नेहं देहि मित्रं देहि सर्वदुरार्णवनाशके। ॐ ह्रीं श्रीं ह्रीं धरलक्ष्म्यै नमः। पुण्यलक्ष्मी नमस्तुभ्यं सर्वभूतहितप्रदायिने। पुण्यं देहि वरं देहि भक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं पुण्यलक्ष्म्यै नमः। फललक्ष्मी नमस्तुभ्यं यशस्विनैके। क्षेमं देहि श्रियं देहि योगक्षेमं महेश्वरी। ॐ ह्रीं श्रीं ह्रीं फललक्ष्म्यै नमः। विश्वलक्ष्मी नमस्तुभ्यं मुक्तिप्रदायिनी। पुत्रान् देहि धनं देहि
शास्त्रं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं विश्वलक्ष्म्यै नमः। हारिणी लक्ष्मी नमस्तुभ्यं नानालङ्कारभूषिते। सुखं देहि दयं देहि विजयं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हारिणी लक्ष्म्यै नमः। यशस्वी लक्ष्मी नमस्तुभ्यं प्रसन्नवरदा। बुद्धिं देहि श्रियं देहि योगज्ञे योगसम्भूते। ॐ ह्रीं श्रीं ह्रीं यशस्वी लक्ष्म्यै नमः। आद्यन्तलक्ष्मी नमस्तुभ्यं श्रीवीरसुरपूजिते। श्रेयं देहि शिवां देहि सर्वैश्वर्यस्सर्ववरदे। ॐ ह्रीं श्रीं ह्रीं आद्यन्तलक्ष्म्यै नमः। जगत्लक्ष्मी नमस्तुभ्यं इन्दुशीतलपूजिते। पूज्यं देहि धनं देहि भवनं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं जगत्लक्ष्म्यै नमः। चतुर्भुजा लक्ष्मी नमस्तुभ्यं त्रिकालं ह्यः पठेन्नित्यं। रम्यं देहि रत्नं देहि सर्वदुष्टभयङ्करी। ॐ ह्रीं श्रीं ह्रीं चतुर्भुजा लक्ष्म्यै नमः। हरिवल्लभलक्ष्मी नमस्तुभ्यं वसुधारिनुलहरी। श्वेतं देहि पद्मं देहि जगति ते जगन्माते। ॐ ह्रीं श्रीं ह्रीं हरिवल्लभलक्ष्म्यै नमः। सुरभलक्ष्मी नमस्तुभ्यं महाशक्ति महोदरे। ज्ञानं देहि लक्ष्मीं देहि महाशक्ते। ॐ ह्रीं श्रीं ह्रीं सुरभलक्ष्म्यै नमः। सर्वभूतहितलक्ष्मी नमस्तुभ्यं मन्त्रमूर्ते सदा देवी। सखोदयं देहि आनन्दं देहि परमात्मिकायै। ॐ ह्रीं श्रीं ह्रीं सर्वभूतहितलक्ष्म्यै नमः। शक्तिलक्ष्मी नमस्तुभ्यं महाशक्ति महोदरे। शक्तिं देहि युक्तिं देहि नानालङ्कारभूषिते। ॐ ह्रीं श्रीं ह्रीं शक्तिलक्ष्म्यै नमः। सुधालक्ष्मी नमस्तुभ्यं महाशक्ति महोदरे। प्रेमं देहि इष्टं देहि हारनूपुर्यै सदा। ॐ ह्रीं श्रीं ह्रीं सुधालक्ष्म्यै नमः। कामाक्षी लक्ष्मी नमस्तुभ्यं श्वेताम्बरधारे। मोक्षं देहि सुचलं देहि योगज्ञे योगसम्भूते। ॐ ह्रीं श्रीं ह्रीं कामाक्षी लक्ष्म्यै नमः। अनुग्रहलक्ष्मी नमस्तुभ्यं सर्वसन्तापहायिनी। आरोग्यं देहि सुलोचनं देहि पद्मासनस्थिते। ॐ ह्रीं श्रीं ह्रीं अनुग्रहलक्ष्म्यै नमः। त्रिलोकलक्ष्मी नमस्तुभ्यं त्रिलोकशोकविनाशिनी। भक्तिं देहि श्लोकं देहि धर्मनिलयदात्री। ॐ ह्रीं श्रीं ह्रीं त्रिलोकलक्ष्म्यै नमः। पद्महस्ता लक्ष्मी नमस्तुभ्यं धनधान्य नमोऽस्तु ते। धरणीं देहि पवनं देहि महालक्ष्मी रमेस्तु ते। ॐ ह्रीं श्रीं ह्रीं पद्महस्ता लक्ष्म्यै नमः। पुण्यलक्ष्मी नमस्तुभ्यं सर्वभूतहितप्रदायिने। पुण्यं देहि वरं देहि भक्तिमुक्तिप्रदायिनी। ॐ ह्रीं श्रीं ह्रीं पुण्यलक्ष्म्यै नमः। सकलभोगसौभाग्यलक्ष्मी नमस्तुभ्यं माता सर्विष्टे। सकलं देहि सौभाग्यं देहि नारायणप्रणयिनी। ॐ ह्रीं श्रीं ह्रीं श्रीपीठलक्ष्म्यै नमः। गन्धलक्ष्मी नमस्तुभ्यं गन्धमाल्याशोभिते।
सुगन्धं देहि सुशीलं देहि हेमाम्बुजपीठे। ॐ ह्रीं श्रीं ह्रीं गन्धलक्ष्मी नमः। पुष्करलक्ष्मी नमस्तुभ्यं कमलाक्षवल्लभे। पुण्यं देहि मोक्षं देहि जगदीश्वरि लोकमातः। ॐ ह्रीं श्रीं ह्रीं पुष्करलक्ष्म्यै नमः। युक्तिलक्ष्मी नमस्तुभ्यं गुणाधिकगुरुतरभाग्ये। प्राणं देहि योगं देहि हरिनीलमयि विभाते। ॐ ह्रीं श्रीं ह्रीं युक्तिलक्ष्म्यै नमः। आश्रयलक्ष्मी नमस्तुभ्यं मधुमाथिनि मन्मथे। आश्रयं देहि आरोग्यं देहि आनन्दकन्दमणि। ॐ ह्रीं श्रीं ह्रीं आश्रयलक्ष्म्यै नमः। नित्यानन्दलक्ष्मी नमस्तुभ्यं कथमपि सहस्रेण शिरसाम्। आनन्दं देहि ऐश्वर्यं देहि मकरन्दश्रुतिजुरि। ॐ ह्रीं श्रीं ह्रीं नित्यानन्दलक्ष्म्यै नमः। कौमारलक्ष्मी नमस्तुभ्यं धर्मैक्यनिष्ठाकरी। रक्षं देहि सुरक्षितं देहि ब्रह्माण्डभाण्डोदरी। ॐ ह्रीं श्रीं ह्रीं कौमारलक्ष्म्यै नमः। वैकुण्ठलक्ष्मी नमस्तुभ्यं दाक्षायिनी सुन्दरी। क्षीरं देहि अमृतं देहि सौभाग्यमाहेश्वरी। ॐ ह्रीं श्रीं ह्रीं वैकुण्ठलक्ष्म्यै नमः। दृश्यादृश्यदीपां कृतलक्ष्मी नमस्तुभ्यं। उर्वी सर्वजयेश्वरि जयकरी। दीपं देहि धीरं देहि प्रज्वली कृपासागरी। ॐ ह्रीं श्रीं ह्रीं दृश्यादृश्यदीपां कृतलक्ष्म्यै नमः।